श्री गुरुभ्यो नमः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। निर्गतासु नभकस्य कालिदासस्य सूक्तिषु प्रीतिर्मधुरसार्द्रासु मञ्जरीष्विव जायते। विश्वविख्यातं पतंजलि महर्षिं कवि सार्वभौमं कविकुल गुरुं कालिदासं च प्रणम्य विश्वयोग दिने अस्मिन् सर्वेभ्यः सुहृद्वरेभ्यः शुभाशयान् मम पक्षतः संस्कृत भारती पक्षतः च आदौ सानन्दं निवेदयामि। अद्य विश्वयोग दिनम्। श्वः अपि विशिष्टं दिनम् अस्ति। कविकुल गुरु कालिदासस्य जयन्ती। अतः मम मनसि चिन्तनम् आगतम्, योगदिनस्याचरणमपि भवेत्, कवि कालिदासस्य स्मरणमपि भवेत् इति विचिन्त्य शीर्षकं स्वीकृतवान् अस्मि। कविकुल गुरोः कालिदासस्य ग्रन्थेषु योगः इति। नाम कवि कालिदासः स्वकीये ग्रन्थे योगशास्त्र विषये उक्तवान् अस्ति। यद्यपि सः योगग्रन्थानां व्याख्यानं न लिखितवान्, तथापि योगशास्त्रानुगुणं योगस्य प्रभावं, योगशास्त्रस्य सारं निरूपयितुं एतत् साध्यं कार्यं केवलं शास्त्रे अस्ति इति न, अस्माकं जीवने आचरणं कर्तुं योग्यम् अस्ति इति निरूपयितुं प्रयत्नं कृतवान् अस्ति कालिदासः। एकं मनुकुलानां मध्ये कथं साध्यम् आसीत् इति प्रदर्शयति। दिव्यजनानां मध्ये कथं योगः साध्यः अस्त्यपि प्रदर्शयति। सर्वथा विज्ञाने वयं वदामः, एकं सिद्धान्तम् अस्ति चेत् सिद्धान्तस्य निरूपणं करणीयं, प्रात्यक्षिकं करणीयम् इति वदन्ति। प्रत्यक्षरूपेण प्रदर्शनं करणीयं, तदा एव अङ्गीकारः भवति। एवं योगशास्त्रस्य अङ्गीकारः भवेत् कदा भवितुमर्हति? प्रात्यक्षिकम् अस्ति, प्रत्यक्षप्रमाणम् इति वदामः। एवं प्रदर्शयितुं शक्नुमः। एवं जनाः आचरितवन्तः, ते फलम् अनुभूतवन्तः इति वक्तुकामः कालिदासः रघुवंशकाव्ये एवं कुमारसम्भवे च अधिकतया योगशास्त्र सारम् उद्बोधितवान् अस्ति।
एकं रघुवंशे कथन संदर्भे कालिदासः वदति बहुविध मार्गाः सन्ति। अस्माकं लक्ष्यं प्राप्तुम् एकः मार्गः स्वीकरणीयः। वेदेषु उक्तमस्ति अस्माकं लक्ष्यं किम्, अस्माभिः कुत्र प्राप्तव्यम् इति। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय इति। लक्ष्यं प्रति अस्मान् नेतुं मार्गाः बहवः सन्ति। यद्यपि बहुविध मार्गाः सन्ति तथापि एकं मार्गम् आश्रित्य यदि प्रयाणं कुर्मः तदा अस्माकं लक्ष्यप्राप्तिः भवत्येव। रघुवंशे कालिदासः एवम् उक्तवान् अस्ति, बहुधापि आगमैर्भिन्नाः पन्थानः सिद्धिहेतवः त्वय्येव निपतन्ति ओघाः जाह्नव्या इव अर्णवे। बहुधापि आगमैः भिन्नाः पन्थानः सिद्धिहेतवः त्वयि एव निपतन्ति ओघाः जाह्नव्याः इव अर्णवे। एषः श्लोकः देवैः उक्तः श्लोकः, नाम देवमुखात् आगतः श्लोकः। नाम नारायणस्य पुरतः देवाः गत्वा रावणस्य पीडां निवेदयन्ति। निवेदनपूर्वं यदा साक्षात् महाविष्णु दर्शनं कुर्वन्ति देवाः तदा स्तोत्रं कुर्वन्ति। तस्मिन् संदर्भे देवाः एवं वदन्ति, सिद्धिहेतवः पन्थानः। अस्माकम् आगमेषु उक्ताः एव। बहुधा नाम बहुप्रकारेण मार्गाः उक्ताः सन्ति। येन केनापि मार्गेण गच्छामः अन्तिमं लक्ष्यमस्ति तद् कुत्र? भगवान् एव। ईश्वरप्राप्तिः, ईश्वरस्य चरणारविन्द प्राप्तिः, ईश्वरं प्रति गमनं तत् साध्यमेव। तत्र बहुविध मार्गाः सन्ति। कर्ममार्गः, ज्ञानमार्गः, एवं योगमार्गः, एवं बहुविध मार्गाः सन्ति एव। किन्तु अन्तिम लक्ष्यं ईश्वरस्य समीपं गन्तव्यम्। ईश्वर साक्षात्कारः, मोक्षप्राप्तिः, भिन्न नाम्नि वयं वदामः। अत्र उदाहरणमपि उक्तवान् अस्ति। गङ्गायाः बहुविध शाखाः सन्ति।
किंतु अंतिमे सर्वाः अर्णवे एव निपतन्ति। एवं मार्गाः विभिन्नाः भवन्तु, किंतु अंतिमे ईश्वरं प्रति प्रापयन्ति एव। अतः यद्यपि बहुविध मार्गाः सन्ति, तत्र योगः इति एकः मार्गः अस्ति। योगशास्त्रे अस्माकम् उन्नतं लक्ष्यं कथं प्राप्तव्यम्, उपायाः के, सर्वं प्रोक्तम्। तेन मार्गेण गताः जनाः, मनुष्याः, मनुकुल वंशीयाः स्वजीवने आचरणं कृत्वा लक्ष्यं प्राप्तवन्तः इति। मनुष्याणां मध्ये योगशास्त्रानुगुणं जीवनं साध्यम् अस्ति, सुखप्रदम् अस्ति इति निरूपयति कालिदासः रघुवंशे। योगमार्ग जीवनं देवाः अपि कुर्वन्ति। विशिष्य कुमारसम्भवे पार्वत्याः जीवनचरित्रे कथं योगशास्त्रस्य प्राधान्यम् आसीत्, कथं सा योगमार्गेण गत्वा योगमार्गम् अवलम्ब्य सिद्धिं प्राप्तवती इत्यपि सम्यक् वर्णितवान्। यद्यपि योग दिनमस्ति, विश्व योग दिनमस्ति, श्वः कालिदासस्य जयन्ती इति कारणेन मम मनसि एषः विषयः आगतः, द्वयोः योगः भवेत्। योगस्य कालिदास जयन्ती, द्वयोः अपि योगः भवेत् इति कारणेन योगशास्त्रस्य अंशाः कथं वर्णिताः सन्ति कालिदासस्य ग्रन्थेषु, विशिष्य रघुवंशे कुमारसम्भवे च इति प्रतिपादयितुम् उद्युक्तोऽस्मि। प्रथमं योगशास्त्रे उक्तमस्ति योगस्य 8 अंगानि इति। यम, नियम, आसन, प्राणायाम, प्रत्याहार, धारणा, ध्यान, समाधयः इति 8 अंगानि सन्ति। समाधयः 8 अंगानि। अतः 8 अंग युक्तं शास्त्रं योगशास्त्रम्। तत्र ये विषयाः पतञ्जलि महर्षिणा अन्यैः आचार्यैः च सूत्ररूपेण व्याख्यानरूपेण उक्तं, तेषां सारं कवि कालिदासः सम्यक् प्रतिपादयति। कथमिति वयं पश्यामः। यद्यपि
बहुत्र योगशास्त्र संबंध विषयाः यद्यपि साक्षात् नास्ति सूक्ष्मतया वर्णिताः सन्ति किन्तु ते विषयाः संपूर्णतया मया न स्वीकृताः। तत्र विद्यमान मुख्य अंशाः एव मया स्वीकृताः। समय अनुगुणं उदाहरणसहितम् अहं प्रतिपादयितुम् इच्छामि। रघुवंशे रघुकुल उत्पन्नानां भूपतीनां गुणवर्णनं यदा करोति तत्र एवम् उक्तवान् अस्ति कालिदासः, वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम्। वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम्। इदानीम् अस्माकं शास्त्रेषु उक्तमस्ति आश्रमचतुष्टयम्। तत्र ब्रह्मचर्यं, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्न्यासाश्रमः इति आश्रमचतुष्टयं प्रोक्तम्। अत्र वाक्ये वानप्रस्थ आश्रम संदर्भे ते नृपाः आश्रम नियमानुगुणं जीवनं कुर्वन्ति। अन्तिमे मोक्ष प्राप्तिः योगमार्गेण योगेन अन्ते तनुत्यजाम् इति। अतः योगमार्गेण जीवनं कृत्वा उन्नतं लक्ष्यं प्राप्तवन्तः रघुवंशजाः महाराजाः। केवलम् एकमेव वाक्यं वा इति चेत् एतद् उपोद्घाते दत्तमस्ति, किन्तु यदा नृपाणां जीवनचरित्रं वर्णयति तत्र तत्र सः उक्तवान् अस्ति कथं वार्धक्यकाले वानप्रस्थाश्रमं प्रविश्य जीवनं कृतवन्तः, कथं योगेन मोक्षं प्राप्तवन्तः, शरीरत्यागं कृतवन्तः इत्यादिकं वर्णितवान् अस्ति। उदाहरणेन द्वित्रान् विषयान् अत्र वदामि। मुनिवनतरुच्छायां देव्या तया सह शिश्रिये गलितवयसाम् इक्ष्वाकूनाम् इदं हि कुलव्रतम्। सूर्यकुलवंशानां कुलव्रतम् एकैकः अपि एवम् आचरति, व्रतरूपेण आचरति, जीवनं करोति। इदम् इक्ष्वाकूणां कुलव्रतम्। किं कुर्वन्ति?
गलित वयसां वार्धक्य काले सपत्नीकः देव्या सह पत्न्या सह मुनिवन तरुच्छायां शिश्रिये। मुनयः यत्र वसन्ति भवनेषु न तरूणां वृक्षाणां छायासु निवसन्ति, लघुलघु निवसन्ति, अरण्ये निवसन्ति। अतः एते अपि यद्यपि महाराजाः तथापि वार्धक्यकाले वृद्धदशायाम् अरण्यवासं कृतवन्तः। एवं यदा वानप्रस्थाश्रम जीवनं कुर्वन्ति तदा इन्द्रियाणां निग्रहणं, सुख भोग विषयेषु स्पृहा न भवति। इन्द्रियाख्यान् इव रिपून् तत्त्वज्ञानेन संयमी इति। यद्यपि पूर्वं लौकिक सुखम अनुभूतवन्तः ते राजानः, तथापि वार्धक्ये इंद्रियाणां निग्रहं कथम्? इंद्रियाणि तु शत्रुभूतानि, अतः रिपून्, इंद्रियाख्यान् रिपून् संयमी। ते इंद्रियाणां निग्रहणं कुर्वन्ति। यथा शत्रूणां निग्रहणं कुर्वन्ति तथा अत्र इंद्रियाणि एव शत्रुरूपेण सन्ति, अतः इंद्रिय निग्रहणं कुर्वन्ति। कारणं ते तत्त्वज्ञाः, वास्तविक जीवन तत्त्वं ते जानन्ति, अतः एवं ते जीवनं कृतवन्तः। एवम् अन्यत्र उक्तवान् अस्ति कालिदासः, पदवीं तरुवल्क वाससां प्रयताः संयमिनां प्रपेदिरे। वल्कलम् इति सामान्य वस्त्रं, वृक्षत्वचा निर्मितं वस्त्रं, तत् धृत्वा इंद्रिय निग्रहणं कुर्वन्ति। प्रयताः संयमिनां प्रपेदिरे। अतः वानप्रस्थाश्रम प्रविष्टाः, आश्रमं प्रविष्टाः राजानः तदनुगुणं जीवनं कुर्वन्ति। वेशभूषणं भिन्नम्। इदानीं सामान्य वल्कलधारिणः, अनन्तरं सुखभोगेषु मनः न प्रवर्तते। इंद्रिय निग्रहणम् इति। एवं दिलीप वंशे जाताः रघुसदृशाः महाराजाः
एतादृशं जीवनं कृतवन्तः। रघोः विषये यदा वर्णयति तदा रघुः सन्यासाश्रमं स्वीकृतवान् इत्यपि कालिदासेन उक्तम्। सकिल आश्रमम् अन्त्यम् आश्रितः, अन्त्यम् आश्रमम् आश्रितः सः, नाम सन्यासाश्रमं, सन्यासं स्वीकृतवान्, सन्यासी आसीत् सः। एवं बहुत्र कालिदासः सूचितवान् अस्ति। वर्णाश्रम धर्मं परिपालयन्ति रघुकुल महाराजाः। एतादृश संदर्भे तत्र तत्र योगशास्त्रानुगुणम् अथवा योगशास्त्र पदम् अपि प्रयोगं करोति, पदस्य प्रयोगं करोति कालिदासः। परिचेतुम् उपांशु धारणां कुशपूतं प्रवयास्तु विष्टरम्। कुशपूतं, विष्टरं नाम आसनं, कुशासनं। पूर्वं तु सिंहासने आसन्, सौकर्ययुक्ते सिंहासने अलंकृतम् आसनम्, किन्तु अत्र कुशः एव, कुशनिर्मितम् आसनम्। कुशन् आसनं पूर्वम्, इदानीं कुश आसनम्। तत्र धारणां परिचेतुम्, धारणा नाम ध्यानं, ध्यानं कर्तुं। कथम्? एकः पृथक्, एकाकी, उपांशु एकाकी, एकः एव पृथक् रूपेण, न तु अन्यैः सह, एकाकी सः ध्यानम् अथवा ध्यानस्य अभ्यासं कर्तुं, परिचेतुं, धारणां परिचेतुं। धारणा इति शब्दः योगशास्त्रे प्रयुक्तः। तस्य अर्थः कः? सूत्रेपि उक्तमस्ति, देशबन्धः चित्तस्य धारणा इति पतंजलि योगसूत्रे उक्तमस्ति। तस्य व्याख्यान संदर्भे तस्य अर्थः एवं प्रतिपादितः, यमादि गुण संयुक्ते मनसः स्थिरता आत्मनि, आत्मनि मनसः स्थिरता धारणा। धारणा नाम आत्मविषये मनसा स्थिरता। सामान्यतया मनः चञ्चलं, मनसः चञ्चलमेव भवति, चाञ्चल्यं भवत्येव, एकत्र न तिष्ठति। किन्तु एकाग्र बुद्ध्या चिन्तनम्, एकाग्रता, तादृश अभ्यासः अस्ति किल, तदेव धारणा। यमादि गुण संयुक्ते मनसः स्थिरता आत्मनि।
एवं शास्त्र प्रयुक्तं पदमपि सुसंदर्भे प्रयोगं कृतवान् अस्ति कालिदासः। एवं आत्मनि नाम ईश्वरे मनः लग्नं भवति। त्वयि आवेशितचित्तानाम् इति एकत्र उक्तवान् अस्ति कालिदासः। त्वयि नाम ईश्वरे, ईश्वरे आवेशितचित्तानाम्, स्थिररूपेण मनः तिष्ठति। एवं मनसः चाञ्चल्यमस्ति तस्य निग्रहणं कृत्वा एकाग्रतया आत्मविषये चिन्तनं तत्कृतवन्तः रघुकुलवंशजाः। पुनः अन्यत्र कालिदासः उक्तवान् अभ्यास निगृहीतेन मनसा हृदयाश्रयं ज्योतिर्मयं विचिन्वन्ति योगिनस्त्वां विमुक्तये। किमर्थं धारणा करणीया? अस्माकं लक्ष्य प्राप्ति निमित्तं विमुक्तये। संसार सागरात् विमुक्तिः तदेव अस्माकं लक्ष्यं। कष्टात् विमुक्तिः, कष्टं नाम जनन मरण कष्टं, तस्मात् विमुक्तिः। तदर्थम् अभ्यास निगृहीतेन, अभ्यास वैराग्याभ्याम् इत्यपि योगसूत्रे आगच्छति। अतः अभ्यासः करणीयः, लक्ष्यप्राप्त्यनुगुणम् अभ्यासः करणीयः। यदि करोति तदा निश्चयेन लक्ष्यप्राप्तिः भवति। एवं योगिनः कुर्वन्ति। भगवन्तं प्राप्तुं साक्षात्कारं कर्तुं योगिनः एवं योगमार्गम् अनुसरन्ति। विष्णुसहस्रनामेऽपि यो हि कृध्यानगम्यम् इति आगच्छति। कीदृशः अस्ति भगवान् ईश्वरः इति वदति। ईश्वरः तु सर्वज्ञः। कालिदासः अपि ईश्वरविषये यदा वदति, नारायणस्य विषये यदा वदति, सर्वज्ञस्त्वम् इति कथयति। सर्वज्ञः इति पदम् ईश्वरः इति उक्त्वा ईश्वर प्रणिधानाद्वा इति एकं सूत्रम्। अनन्तरम् ईश्वरः इति यदा तस्य लक्षणं वदति, सर्वज्ञः सः इति निवेदयति। अतः योगशास्त्रे यत् पदम् उक्तं तं पदम् उपयुज्य शास्त्रसारं वर्णयति कालिदासः। अन्यत्र अस्य शब्दस्य प्रयोगं कृतवान् अस्ति। प्रणिधानात् गुरुः आश्रमस्थितः गुरुः प्रणिधानात् इति। नाम सन्दर्भः अजविलापः।
अजविलाप संदर्भे तस्य दुःख परिहारः कः इति निवेदयितुं कुलगुरुः वसिष्ठः दुःखस्य कारणं किम् इति ज्ञातुकामः ध्यानं करोति। प्रणिधानात् ध्यानात् ध्यानकारणात् सः विज्ञाय कारणं ज्ञात्वा अनन्तरं निवेदयति। एवमस्ति कारणं, भवतः शोकस्य कारणम् एवमस्ति, अतः चिन्ता मास्तु, अग्रे भवान् स्वस्थः भवति इति निवेदयति। तस्मिन् सन्दर्भे प्रणिधानात् इति शब्दस्य प्रयोगः कालिदासेन कृतः अस्ति। प्रणिधानात् इति शब्दः योगसूत्रेऽपि प्रयुक्तः। ईश्वर प्रणिधानात् वा इति एकं सूत्रम्। ईश्वरः कः इति यदा सूत्रं वर्णयति एवमस्ति सूत्रं, तत्र निरतिशयं सार्वज्ञबीजम् इति। ईश्वरः तु बहु सरलरूपेण शास्त्रपदं प्रयुक्तवान् अस्ति कालिदासः, सर्वज्ञस्त्वम् इति, प्रणिधानात् इति। एवं योगशास्त्रे प्रयुक्तानां शब्दानां संदर्भानुसारम् उचित संदर्भेषु कालिदासः प्रयोगं शब्दानां प्रयोगं कृतवान् अस्ति। तद्वारा यद्यपि साक्षात् व्याख्यानं नास्ति, तथापि वयं शास्त्रार्थं ज्ञातुं शक्नुमः। एवं अन्यत्रापि उक्तवान् अस्ति, प्रयुक्तवान् अस्ति कालिदासः। शिश्रिये श्रुतवताम् अपश्चिमः पश्चिमे वयसि नैमिषं वशी। श्रुतवतां पंडितानां मध्ये अपश्चिमः अग्रेसरः सः, पंडितेषु सः श्रेष्ठः अग्रेसरः सः। वयसि पश्चिमे वयसि वार्धक्य दशायां नैमिषं वशी, नैमिषारण्यं गतवान् वशी इति। तत्र इंद्रिय निग्रह युक्तः सः। अतः मम कथनस्य सारः एषः अस्ति। रघुकुल जाताः राजानः स्वजीवने योगमार्गम् आश्रितवन्तः, तदनुगुणं जीवनं कृत्वा मोक्षपदं प्राप्तवन्तः इति। वार्धक्ये मुनिवृत्तीनां योगेनान्ते तनुत्यजाम्। इदानीं तनुत्यजाम् एतावत्पर्यन्तं वार्धक्ये मुनिवृत्तिम् आश्रितवन्तः इति उदाहरणानि दृष्टवन्तः। योगेनान्ते तनुत्यजाम्, योगेन तनुत्यजाम्, अन्ते जीवनस्य अन्ते। तत्र एकः महाराजः, तस्य नाम पुत्रः इति। तस्य पुत्रः पुष्यः। पुत्रः
पुत्रस्य पुष्यस्य कृते स्वराज्यं दत्वा भवानेव राज्य परिपालनं करोतु इति दायित्वं दत्वा सः वानप्रस्थाश्रमं गतवान्। तत्पूर्वं तत्र गत्वा आचार्यं दृष्ट्वा आचार्यस्य सकाशात् योगशास्त्रम् अधीत्य मोक्षं प्राप्तवान् इति वर्णयति कालिदासः। महीं महेच्छः परिकीर्य सूनौ मनीषिणे जैमिनये अर्पितात्मा तस्मात् स योगात् अधीत्य योगम् अजन्मने अकल्पद जन्मभीरुः। पुनः जन्म मा भवतु इति विचिन्त्य सः योगशास्त्रम् आश्रित्य जीवनं कृतवान्। तत्र गुरुः जैमिनिः महर्षिः मनीषे जैमिनये अर्पितात्मा संपूर्णं शिष्यरूपेण गत्वा गुरोः सकाशे सयोगात् तस्मात् सयोगात् तस्मात् जैमिनि महर्षिः अस्ति किल तस्मात् सयोगात् सः योगी तस्मात् योगम् अधिगम्य योगशास्त्रं ज्ञात्वा अनन्तरं मोक्षपदं प्राप्तवान् इति। अन्यत्रापि लक्ष्मणस्य विषये उल्लेखः कृतः अस्ति। देहत्यागेन योगवित् इति। लक्ष्मणः योगशास्त्रं सम्यक् जानाति, तस्य शरीरं योगशास्त्रेण त्यक्तवान् इति। एवम् अन्यत्रापि रघुवंशे योगशास्त्र संबंधपदानि उक्तवान् अस्ति। वशी, संयमी, इंद्रिय निग्रहः एतादृश पदानि। एतत् सर्वम् अस्माभिः ज्ञातव्यम्। योगः शरीरस्य बलं ददाति। यद्यपि कृशः भवति तथापि दुर्बलः न भवति। शरीरम् आद्यं खलु धर्म साधनम् इति। केवलम् आहारं खादामः तदा एव पुष्टिः अस्ति इति न, किन्तु योगमार्गेण जीवनं कुर्मः। दर्शने कृशत्वमस्ति तथापि शक्तियुक्ताः भवामः। लक्ष्य प्राप्तिः निश्चयेन भवत्येव। अतः रघुवंश महाकाव्ये योगशास्त्रानुसारं जीवनं कृतवन्तः अस्माकं पूर्वजाः इति प्रदर्श्य, एवं योगमार्गः साधुमार्गः अस्ति। ये योगमार्गम् आश्रयन्ति ते निश्चयेन सिद्धिं प्राप्नुवन्ति। तत्र लवलेशोऽपि संशयः नास्ति इति सोदाहरणं निरूपितवान् अस्ति कालिदासः। एवं कुमारसम्भवेऽपि योगशास्त्रे सः सूक्ष्मांशान् निवेदयति। तत् कथमिति पश्यामः। योगशास्त्रं
षट् दर्शनेषु अन्यतमं शास्त्रम्। पतंजलि महर्षिणा योगसूत्राणि विरचितानि। तस्य योगसूत्रग्रन्थे समाधिपादः, साधनपादः, विभूतिपादः, कैवल्यपादः इति भागचतुष्टयम् अस्ति। साधनपादे आदिमं सूत्रं तपस्वाध्याय ईश्वर प्रणिधानानि क्रियायोगः। अत्र तपः इति उक्तम्। तपः क्रियायोग अंतर्गतम् अंशम्। तपः इत्युक्ते किम्? व्याख्याने अतीव सरलरूपेण उक्तं। हित मित मेध्य अशनं तपः इत्युक्ते आहार नियमः इत्यर्थः। आहार नियमेन तपः क्रियते। नाम तपसः प्राधान्यमस्ति तत् संदर्भे आहार नियमः अनिवार्यः अस्ति। एतेन किं वा प्रयोजनं? तत्र योगशास्त्रे उक्तं क्लेश तनूकरणम् इति। क्लेशानां नाशनम् इत्यर्थः। क्लेशाः के? अविद्या, अस्मिता, राग, द्वेष, अभिनिवेशाः पंच क्लेशाः। एते पंच क्लेशाः तपसा तपोबलेन तदा तपः क्रियते तदा एतेषां क्लेशानां निवारणं भवति, नाशनं भवति। क्लेशात् निवारिताः भवामः इत्यर्थः। ये तपः आचरन्ति ते क्लेशैः पंचक्लेशैः निवारिताः भवन्ति। पंचक्लेशात् दूरं गच्छति नाम पंचक्लेश रहिताः भवन्ति। एतस्य फलं विशिष्य एकस्मिन् सूत्रे उक्तमस्ति। कायेन्द्रिय सिद्धिः अशुद्धिक्षयात् तपसः। तपसः फलं किं? कायेन्द्र सिद्धिः। अनन्तरं किं? कदा कायेन्द्र सिद्धिः भवति? काय इंद्रिय सिद्धिः। कायेन्द्रिय सिद्धिः अशुद्धिक्षयात्। क्लेशानां निवारणात्। क्लेश निवारण अनन्तरं काय शुद्धिः इंद्रिय शुद्धिः भवति। कायेन्द्रिय शुद्धिः। कायेन्द्रिय सिद्धिः अशुद्धि क्षयात् तपसः इति उक्तमस्ति। तस्य तात्पर्यं, सूत्रस्य तात्पर्यं किं? क्लेशनाशात् कायस्य अनिमादि सिद्धिः इंद्रियाणां सूक्ष्म
व्यवहित प्रकृष्टानाम् अर्थ ग्राहित्व सिद्धि भवति इति सूत्रार्थः। कुमार संभवे कविकुल गुरुः कालिदासः पंचम सर्गे पार्वत्याः तपसः आचरणं सुविस्तरं वर्णितवान् अस्ति। तत्र यदा पार्वती तपः करोति तदर्थं पूर्वम् उचितवेषेण तपः आचरति। कथं? पूर्वं यदा राजभवने आसीत्, कारणं एषा तु राजकुमारी, राजभवने आसीत्, तदा तस्याः वस्त्रं कीदृशं वस्त्रम्? अत्यन्त मूल्ययुक्तं वस्त्रं। किन्तु यदा तपः करोति तदा सा वल्कलवस्त्रं धरति। कुत्र वासः तस्याः? राजभवने न, वनप्रदेशे एकस्मिन् आश्रमे वासः। आश्रमे वस्त्रं वल्कलवस्त्रम्, अत्यन्त सामान्यं वस्त्रम्। अनन्तरं पूर्वं राजभवने यदा आसीत् तदा आभरणानि धरति, किन्तु इदानीं तत्सर्वं त्यक्तवती। केश अलङ्कारं करोति, अलङ्कृत केश आसीत् पूर्वं, किन्तु इदानीं जटां धरति। पूर्वम् उत्तम आसने उपविशति, किन्तु इदानीं कुशासने उपविशति। पूर्वं स्वर्णेन निर्मितां मेखलां धरति, किन्तु इदानीं कुशनिर्मित मौञ्जीं धरति। कटि मध्ये मौञ्जी नाम कटिसूत्रम्। पूर्वं मञ्चे अत्यंत सौकर्ययुक्ते मञ्चे शयनं करोति पूर्वं, किन्तु इदानीं स्थण्डिले नाम शिलातले भूतले शयनं करोति। इदानीं नदी प्रतिदिनं नदी मध्ये स्नानं करोति, तीर्थस्नानं करोति। पूर्वं यदा शैत्यकालमस्ति उष्णोदके करोति, किन्तु अत्र सर्वथा नदी मध्ये एव स्नानं। पूर्वं सहायं कर्तुं बहवः जनाः भवन्ति, सेविकाः बह्व्यः भवन्ति, किन्तु अत्र एकाकिनी सा तस्याः कार्यं सर्वं स्वयं करोति। अनन्तरम् आश्रमे सस्य लता वृक्षाणां पोषणं करोति, रक्षणं करोति। अनेन प्रकारेण नित्यजीवनम् आश्रमे
पार्वत्याः। यद्यपि किञ्चित् कालं तपः आचरति, किन्तु तस्याः इच्छा अस्ति फलप्राप्तिः तु अतिशीघ्रं भवेत् इति। तर्हि किं करणीयं? तीव्रता प्रकटनीया। यदि तीव्रतया तपः करोति तदा फलं शीघ्रं भवति। योगसूत्रेपि उक्तमस्ति, दीर्घकाल नैरन्तर्य सत्कार आसेवितः दृढभूमिः तीव्र संवेगानाम् आसन्नः। एकदिनं दिनद्वयं कुर्मः, योगसिद्धिः न भवति। दीर्घकालं वयं कुर्मः इति। अनन्तरम् एकमासं करोमि, अनन्तरम् एकमासं विरामः, पुनः एकमासं करोमि, एवं विच्छिन्नरूपेण करोति, तस्य फलं न भवति। अतः यत् करोति दीर्घकालं निरन्तररूपेण करणीयम् इति। अनन्तरं कथं करोमि? बहु सावधानं मन्दं करोमि वा? न, मन्दं करोति फलप्राप्तिः अपि मन्दं भवति। शीघ्रं फलप्राप्तिः भवेत् इत्युक्ते किं करणीयं? तीव्रतया करणीयं। तदेव सूत्रं वदति, तीव्र संवेगानाम् आसन्नः। आसन्नः नाम समीपम् इत्यर्थः। फलसिद्धिः, कार्यसिद्धिः बहु निकटे भवति, समीपे भवति, नाम शीघ्रं फलसिद्धिः फलप्राप्तिः भवति इत्यर्थः। अतः पार्वती देवी तीव्र तपसा फलं प्राप्तुम् इच्छति। कथं कथं कृतवती इति वर्णितवान् अस्ति। केवलं साररूपेण वदामि। पंचाग्नितपः इति अस्ति। नाम तां परितः ग्रीष्मकाले अग्नयः भवन्ति। होमाग्नयः भवन्ति। पंचम अग्निः तु सूर्यः। अत्यंत सूर्य आतपे अग्नीनां मध्ये तपः आचरति। तस्य नाम पंचाग्नितपस् इति वदति। किं भवति? उष्णकालः पूर्वमेव उष्णमस्ति, किन्तु तन्मध्ये सा परितः अग्निं संस्थाप्य तपः आचरति। तदा शरीरक्लेशः भवति, तथापि एकाग्रचित्तेन ध्यानं करोति, एवं अभ्यासं करोति। ग्रीष्मकालेषु शैत्यकालः अत्यंत शैत्यं भवति। सामान्यम् उष्णजले एव वयं स्नानं कुर्मः शैत्यकाले। किन्तु एषा प्रतिदिनं नदी स्नानं करोति। शैत्यकाले अपि नदी स्नानं करोति। अत्यंत शीतल जले तपः करोति। नाम शरीरं पूर्णं जले भवति, केवलं कंठात् उपरि भागः
शिरोभागः बहिः तिष्ठति। एवं शीतलकाले जले तपः आचरति। तादृश उग्रतपसा तस्याः लक्ष्यं प्राप्तुम् इष्टवती। एतस्मिन् सन्दर्भे कथं तस्याः ध्यानस्थितिः आसीत् इति वर्णयति कालिदासः। स्थिताः क्षणं पक्ष्मसु ताडिताधराः पयोधरोत्सेध निपात चूर्णिताः वलीषु तस्याः स्खलिताः प्रपेदिरे चिरेण नाभिं प्रथमोदबिन्दवः। नाम ग्रीष्मकाले पंचाग्नि तपः कृत्वा अग्रिमकालः तु वर्षाकालः। तस्मिन् वर्षाकाले प्रप्रथमदिनं तदा वृष्टिः पतति, जलबिन्दवः उपरिष्टात् पतन्ति। तस्याः शरीरे यथा पतति जलबिन्दूनां गतिः कथम् आसीत् इति वर्णयति। प्रथमं बिन्दवः पक्ष्मसु किंचित् क्षणं किंचित् कालं तिष्ठति, बिन्दवः तिष्ठन्ति, अनन्तरम् अधरं प्रति आगच्छति, अनन्तरं वक्षस्थलम्, अनन्तरं कटिप्रदेशम्, अनन्तरं नाभिस्थानम्। एवम् अनेन क्रमेण जलबिन्दूनां गतिः आसीत् इति। अनेन किं वक्तुम् इच्छति इति चेत् तस्याः ध्यानसन्दर्भे शरीरस्थितिः कथम् आसीत् इति। इतोपि एकं श्लोकं समान अर्थयुक्त श्लोकः अस्ति, तं श्लोकम् अहं वक्तुम् इच्छामि। शिवः अपि तपः आचरति। तृतीय सर्गे कालिदासः शिवस्य ध्यानस्थितिं वर्णयति। किंचित् प्रकाश स्थिमितोग्र तारैः भ्रू विक्रियायां विरत प्रसंगैः नेत्रैः अविस्पन्दित पक्ष्ममालैः यक्षीकृत घ्राणम् अधोमयूखैः। शिवस्य ध्यान विषये उपविशति, अनन्तरं ध्यानं करोति किल। कथं तस्य ध्यानस्थितिः आसीत्? नासिकायाः अग्रभागं पश्यति, पूर्णं नेत्रं न उद्घाटितं, किंचित् मात्रेण नेत्रस्य उद्घाटनमस्ति, अनन्तरं स्पन्दनं विना। निश्चल रूपेण सः ध्यानं कुर्वन् अस्ति इति श्लोके वर्णयति। द्वयोः श्लोकयोः अवगमनार्थं वयं
भगवद्गीता श्लोकं परिशीलयामः। अहं चिन्तयामि योगशास्त्रम् अनन्तरं भगवद्गीताम् अनुसृत्य प्रतिभा शक्त्या कालिदासः लिखितवान् वर्णितवान् पार्वती देव्याः ध्यानस्थितिम् एवं शिवस्य ध्यानस्थितिम् इति मन्ये। भगवद्गीता श्लोकः एवम् अस्ति। समं काय शिरोग्रीवं धारयन् अचलस्थितं संप्रेक्ष्य नासिकाग्रं स्वं दिशश्च अनवलोकयन्। तस्य अनुवर्तनमस्ति। अग्रिमश्लोकः अस्ति। प्रशान्तात्मा वीतभीः ब्रह्मचारि व्रते स्थितः मनः संयम्य मच्चित्ते युक्त आसीत मत्परः। तस्य मनः निगृहीतः, मनः संयम्य। तत्र मनसि चाञ्चल्यं नास्ति, अत्यंत शान्तं मनः व्रत आचरणे उग्रता यथा उपविशति तस्य स्थितिः। समं काय शिरोग्रीवं सर्वं साक्षात् उपविशति। सर्वं एक रेखां स्थापयामः चेत् कथं भवति, एवं समरूपेण, वक्ररूपेण न समरूपेण अस्ति कायः। तत्र चलनमेव नास्ति। दृष्टिः तु नासिकायाः अग्रभागं पश्यति। दृष्टिः नासिकायाः अग्रभागस्य उपरि भवति। अनन्तरं पुरतः पृष्ठतः समीपे किं चलति इति दृष्टिः नास्ति, दर्शनमेव नास्ति। एवं एकाग्रतया तिष्ठति। यः तिष्ठति सः मम समीपम् आगच्छति इति गीतायाम् उक्तवान् अस्ति किल। एतस्य श्लोकस्य अर्थः एव अत्र प्रतिपादितः। पार्वत्याः विषये, ध्यानस्थितिविषये, शिवस्य ध्यानस्थितिविषये अपि। पुनः आसनविषये सः कालिदासः वर्णितवान् अस्ति। शिवः कथम् उपविशन् ध्यानं कृतवान्। पर्यङ्कबन्ध स्थिरपूर्वकायं ऋज्वायतं सन्नमितो भयांसम् उत्तानपाणिद्वय सन्निवेशात् प्रफुल्लराजीवमिव अंकमध्ये। शिवः पर्यङ्कम् इत्युक्ते वीरासनम् इत्यर्थः। वीरासने उपविशन् अस्ति। शरीरस्य अधः भागः, अधोभागः स्थिररूपेण तिष्ठति, चाञ्चल्यं नास्ति। अनन्तरं स्कन्धद्वयं किञ्चित् अधः
सन्नमितम सन्नमित उभय अंशम अंशद्वयमपि किंचित मात्रेण अधः अस्ति नमित रूपेण अवनिमित रूपेण अस्ति अनन्तरं हस्तद्वयं तस्य अंके स्थापितवान् अस्ति इति सामान्यं चित्रेषु वयं पश्यामः यत्र शिवः ध्यानं कुर्वन् अस्ति इति चित्रं भवति तत्र पश्यन्तु एवमेव एतस्य वर्णनमपि अस्ति अत्र अंकस्य उपरि हस्तस्थापनम् इति अस्ति किल तदर्थं शास्त्रेषु एकः श्लोकः उक्तः अस्ति उत्तानिते करतले करम् उत्तानितं परम् आदाय अंकगतं कृत्वा ध्यायेत् कथं ध्यानं करणीयं हस्तद्वयं सम्यक् उपविश्य हस्तद्वयमपि अंके निवेश्य ध्यानं करणीयम् अतः कालिदासः कल्पनां कृत्वा काव्यं लिखति इति न मूलकथां स्वीकृत्य स्वप्रतिभा शक्त्या नावीन्यम् आनाय्य शास्त्रानुसारं सः वर्णनं करोति अतः कालिदासस्य वैशिष्ट्यं एतदेव शास्त्रानुगुणं तस्य विवरणं भवति सर्वेषु काव्येषु वयं द्रष्टुं शक्नुमः राजनीति शास्त्रं भवति योगशास्त्रं भवति वेदान्तशास्त्रं भवति धर्मशास्त्रं भवति एवं शास्त्राणां सारभूतरूपेण काव्यं रचितवान् अस्ति कालिदासः अवगमनमपि सरलं शास्त्रं यदा साक्षात् पठामः व्याख्यानादिकं पठित्वा गुरुमुखात् अभ्यासः करणीयः निरन्तरम् अध्ययनं करणीयं तदा एव अवबोधः भवति किन्तु सरलतया रसरूपेण काव्यसारं दत्तवान् अस्ति कालिदासः अतः सामान्य कविः महाकविः इति प्रसिद्धः जातः कविकुल गुरुः इति प्रख्यातः अभवत् सः श्वः तस्य जन्मदिनम् इति कारणेन तस्य स्मृतिं कृत्वा तस्य ग्रन्थानां पठनार्थं वयं प्रयत्नं कुर्मः इत्यपि मम विज्ञापनां निवेदयामि सामान्यं वयं प्रतिदिनं देहाभ्यासं कुर्मः देहाभ्यासेन शरीरस्य बलं भवति देहाभ्यासः अनन्तरं योगाभ्यासः तर्हि भेदः अस्ति वा इत्युक्ते भेदः अस्त्येव देहाभ्यासेन देहे एकं सौकर्यं भवति अस्माकं कार्यकरणं सरलं भवति इत्येव किन्तु योगाभ्यासेन न केवलं शरीरस्य
शक्तिः, बुद्धेः शक्तिः, मनसः शक्तिः, सर्वं ईश्वर शक्त्या सह सम्मिलितं भवति। अतः देहाभ्यासः योगाभ्यासः द्वयोः भेदः अस्ति। चित्तशुद्धिः भवति, तद्वारा दीर्घकालं यदा तीव्रतया योगाभ्यासं कुर्मः तदा अस्माकम् इष्टफलसिद्धिः भवति, मोक्षप्राप्तिः अपि भवति, उन्नतं लक्ष्यं प्राप्तुं शक्नुमः योगाभ्यासेन। किन्तु देहाभ्यास कारणेन देहस्य मात्रं बलं भवति। कालिदासः वदति शरीरम् आद्यं खलु धर्मसाधनम्। कार्यसाधनम् इति न उक्तवान् कालिदासः, धर्मसाधनम् इति उक्तवान्। धर्म आचरणार्थं शरीरम् आवश्यकम्, अतः तस्य पोषणं करणीयम्। किन्तु कथं? योग सूत्रानुसारं, योग शास्त्रानुसारं शरीरस्य संरक्षणं कुर्मः, तदा अस्माकम् इष्टफलप्राप्तिः सिद्ध्यत्येव। यावत्पर्यन्तं वयम् आचरणं कुर्मः, आचरणं कृत्वा यदा फलं प्राप्नुमः तदा फलप्राप्ति अनन्तरम् अस्माकं क्लेशाः गच्छन्ति एव। आकर्म फलोदय पर्यन्तम्। अत्र रघुवंशे वदति सोऽहमाजन्मशुद्धानाम् आफलोदय कर्मणाम् इति। फलप्राप्ति पर्यन्तं कर्म करणीयम्। सिद्धिपर्यन्तम्, अस्माकं कार्यसिद्धिपर्यन्तं योगः करणीयः। यदा वयं योगसिद्धिं प्राप्नुमः तदा अभ्याससन्दर्भे ये क्लेशाः अस्माभिः अनुभूताः, क्लेशाः गच्छन्ति एव। पुनः अस्माकम् उज्जीवः भवति। तदेव वदति कालिदासः, क्लेशः फलेन हि पुनर्नवतां विधत्ते। पुनः नवतां विधत्ते, नवत्वम् आगच्छति, अपूर्वा शक्तिः आगच्छति, पूर्वतन क्लेशाः गच्छन्ति एव। तत्सर्वं स्मरामः, कारणम् इदानीम् अपूर्व शक्तिं वयं प्राप्तवन्तः। अतः वयं योगशास्त्रं पठामः, अनन्तरं योगशास्त्रानुसारं जीवनं कर्तुं वयं प्रयत्नं कुर्मः। तदर्थं योगाचार्याणाम् अनुग्रहः भवेत् इति प्रार्थनां कुर्मः। अस्माकं शक्तिः यदा योगशास्त्रानुसारं वर्धिता भवति तदा अस्माकं कार्येपि सफलता भवति। तदर्थं निरन्तरं वयं पठामः, अस्माकं कार्यं कुर्मः। तद्वारा बहूनां
कार्यकर्तॄणां निर्माणं कुर्मः, देशभक्तानां संरक्षणं कुर्मः, देशभक्तानां निर्माणं कुर्मः। अस्माकं देशः भारतदेशः सर्वेषां देशानां मार्गदर्शकरूपेण भवेत्, भवत्येव। तदर्थं वयं सर्वे योगशास्त्रम् एकं साधनमिति स्वीकृत्य साधनेन तत्साधनेन साध्यं नाम उत्कृष्टं स्थानम् अस्माकं देशस्य भवेत्। सर्वे जनाः सुखिनो भवन्तु इति वयं सर्वथा चिन्तनं कुर्मः, प्रार्थनां कुर्मः, तदर्थं कार्यं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवादः। पुनर्मिलामः श्वः। कालिदासस्य जयन्ती अस्ति, तदर्थम् अद्य एव अहं सर्वेषां कृते शुभाशयान् निवेदयामि। नमस्कारः।